ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् 12 पाठे तत्र वयं सर्वादौ तावत् तत्र अनाप्यकः इति सूत्रसम्बद्धं विचारं कृतवन्तः। तत्र अनेन इत्यस्य उदाहरणस्य सर्वादौ सिद्धिः कृता। इदः अनादेशः अनाप्यकः इत्यनेन तत्र क्रियते। अककारस्य इदमः अन् इति स्यात् आभिविभक्तौ इति तस्य अर्थः च अस्माभिः तत्र दृष्टः। ततः भ्यामादौ तावत् हलिलोपः इति सूत्रं पठितम्। अककारस्य इदमः इदः लोपः भवति, नाम समग्रस्यापि इदः इद् इत्यस्य लोपः भवति। आपि हलादौ इति तादृशी हलादिः विभक्तिः परतः भवेत्, या विभक्तिः आप् प्रत्याहारे अन्तर्भवेत्। तत्र टा इत्यतः आरभ्य सुप् इत्यस्य पकारं यावत् प्रत्ययाः अथवा विभक्तयः याः वर्तन्ते तासाम् आप इति नाम अत्र गृह्यते, न तु टाप् चाप् डाप् व्याख्यानात्। तदनन्तरं तत्र इद् इत्यत्रापि अन्त्यस्य दकारस्य एव तत्र आदेशः यथा न स्यात्, परन्तु समग्रस्यापि इद् इत्यस्य स्थाने आदेशः स्यात्, अर्थात् अलोन्त्यस्य इति न प्रवर्तेत। तदर्थं तत्र परिभाषा उक्ता अथवा वार्तिकमुक्तं नानर्थके लोन्त्यविधिरनभ्यासविकारे इति। तस्य अर्थः दृष्टः। अनर्थके अलोन्त्यविधिः न प्रवर्तते, परन्तु अयं निषेधः अभ्याससम्बद्धः विकारः यदि कश्चन जायमानः वर्तते तत्र नैव प्रवर्तते इति उक्तम्। तदनन्तरं तत्र सूत्रं पठितमस्माभिः आद्यन्तपदे एकस्मिन् तस्य आवश्यकता अभ्याम् इत्यवस्थायाम् आपतिता। तत्र वस्तुतः इदं सूत्रम् अस्माभिः पठ्यमानमेव वर्तते। तत्र इदम् इत्यस्य अ इति एवं रीत्या प्राप्तिः सञ्जाता। ततः अनन्तरं सुपि च इति दीर्घेण भाव्यम् आभ्याम् इति रूपं साधनीयं भवति, परन्तु सुपि च इति सूत्रं तु कथयति अदन्तस्य अङ्गस्य दीर्घः भवति ञयादौ सुपि परतः। अत्र यः अकारः वर्तते सः अकारः तु एकः एव वर्तते, सः तु कस्यापि अन्ते नास्ति, कस्यापि आदिः नास्ति। अतः अदन्तत्वं कथं लभ्येत? अदन्तत्वस्य च सम्पादनाय एव अत्र आद्यन्तपदे एकस्मिन् इत्युक्तं। तस्य अर्थः दृष्टः अस्माभिः। एकस्मिन् क्रियमाणं कार्यम् आदौ इव अन्त इव च स्यात्। तद् तत्र आदिवत्वेन स्वीक्रियते, तत्र अपेक्षानुसारं च अन्तवत्वेनापि स्वीक्रियते। नाम एकस्मिन्नेव आदित्वस्य अन्तत्वस्य च अतिदेशविशेषः एषः एतेन सूत्रेण क्रियते।
तस्मात् अयम् अकारः अयम् अ इति एकः एव अस्ति, तथापि आद्यन्तपदे एकस्मिन् नाम एकस्मिन्नेव आद्यन्तपदभावं पुरस्कृत्य प्रकृते अयम् अकारः स्वस्य एव अन्ते लभ्यते, अयम् अकारः एकः एव अस्ति चेदपि अदन्तत्वं भजते। तस्मात् सुपिच इत्यस्य सूत्रस्य प्रवृत्त्यर्थम् अत्र या कापि समस्या न भवति। आभ्याम् इति मेलनेन आभ्याम् इति रूपं तत्र सिद्धं भवति। समीचीनम्। तत्र अस्मिन्नेव सन्दर्भे गतपाठस्य अन्ते व्याख्यायाः काश्चन पङ्क्तयः अस्माभिः दृष्टाः। तत्र सूत्रार्थस्तु इङ्गितीकृत एव। तदाह एकस्मिन् क्रियमाणम् आदाविवान्त इव च स्यादिति। ततः तदादितदन्तयोः क्रियमाणं कार्यं तदादौ तदन्ते इव च असहाये अपि स्यात्, नाम असहाये नाम एकस्मिन्नपि वर्णे स्यात् इत्यर्थः इति तस्य अर्थः अस्माभिः दृष्टः। ततः अग्रे तत्र एकस्मिन् इति किं दरिद्रातेः एरच् इति न इति असहायः एव सः स्यात्, तेन सह अपरः कश्चन स्वरो वा व्यञ्जनं वा न स्यात्। दरिद्रातेः इत्यत्र तु इकारः यः वर्तते दरिद्र इति रेफोत्रवर्ती इ इति यः वर्तते, सम्यक्। यदि एकस्मिन् इति न उच्येत तर्हि आद्यन्तवत् इत्येव उक्ते सति यः कोऽपि वर्णः सः एकाकी भवतु अथवा न भवतु अथवा अन्यैः वर्णैः सह भवतु, सः एक एव वर्णः आद्यन्तपदभावं प्राप्नुयात्। आद्यन्तपदभावं सम्प्राप्य ततः एरजादयः स्युः। दरिद्र इति नामधातुः यः वर्तते तत्र रेफोत्रवर्ती यः इकारः, तस्मात् अच प्रत्ययः स्यात्, ततः गुणः स्यात्। दरिद्रे दरि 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 दरे द्र अयादेशः दरिद्रय द्र किमपि अनपेक्षितमेव अनिष्टं रूपम् अत्र लभ्येत। अतः एकस्मिन् नित्युक्तम् इति एतावान् विचारः अस्माभिः तत्र गतपाठे कृतः। अधुना तावत् तत्र हलन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे तत्र त्रयोदशः पाठः अग्रे भवति आरब्धः। तत्र कथयति अग्रे व्याख्याता आदिवत्वफलं, नाम अन्तवद्भावं तु अवगतवन्तः वयम्। अन्तवद्भावस्य अथवा अन्तवत्वस्य अतिदेशस्य फलं तु अभ्याम् आभ्याम् इत्यत्र दृष्टं। सुपिच इत्यस्य प्रवर्तनाय आद्यन्तपदभावः कृतः इति तस्य फलं दृष्टं, परन्तु आदिवत्वं कुतः? तस्य क्वापि किमपि प्रयोजनं फलं वा वर्तते वा इति चेत् अस्ति। कथं तदुच्यते अग्रे। औपगवः इत्यादौ अणप्रत्ययात् उदात्तत्वं नैव अणप्रत्ययादि उदात्तत्वं। तत्र औपगव इति शब्दः वर्तते। कथं तस्य सिद्धिः? उपगोः अपत्यं पुमान् इति सिद्धिः भवति। सम्यक्। उपगुशब्दात् तस्यापत्यम् इत्यस्मिन् अर्थे तस्यापत्यम् इत्यनेन अण इति प्रत्ययः भवति। उपगु अण आदिवृद्धिः भवति। औपगु अण ओर्गुणः इत्यनेन ओत्वं भवति, नाम गुणः भवति उकारस्य स्थाने। औपगो अ, ततः
ओ इति यः वर्तते तस्य अवादेशः भवति औपगव् औपगव इति लभ्यते। ततः किं कथयति नाम तस्य फलं किं कथयति? औपगवः इत्यादौ अणप्रत्ययाद्युदात्तत्वं नाम परतः अण इति यः प्रत्ययः वर्तते तस्य उदात्तत्वं भवति। तर्हि तत्र किमुच्यते? अणप्रत्ययाद्युदात्तत्वं नाम अणप्रत्ययः यः वर्तते तस्य आदेः उदात्तत्वं भवति इत्युच्यते। उदात्तविधानं स्वरप्रकरणे इतोपि स्फुटीभविष्यति। सम्यक् किमुच्यते? उपगुशब्दात् यः अणप्रत्ययः विहितः तस्य अणप्रत्ययस्य आदेः उदात्तत्वं भवतु। आद्युदात्तश्च इति सूत्रमपि अस्ति। तर्हि तत्र अण इति यः प्रत्ययः अस्ति सः वस्तुतः एक एव अस्ति, असहायः वर्तते। तत्र णकारः नास्ति, तस्य णकारस्य तु इति संज्ञा भवति, अ इत्येव अवशिष्यते। उपगु अ तावदेव। एषः यः अ वर्तते अस्य आद्युदात्तत्वं विधातव्यम्। इदानीम् अस्ति एव एकः, तर्हि सः कस्यचित् आदिः वर्तते इति कथं वयं तत्र निर्णयं स्वीकुर्याम वा न वा? कथं निर्णयेम? न च अयम् अ इति णकारस्य आदिः वर्तते, न। कुतः? इतां तु ग्रहणं न भवति, तेषां तु लोपः भवति। अनुबन्धविनिर्मुक्तस्य एव व्यवहारकाले ग्रहणं भवति अथवा रूपसिद्ध्यर्थं ग्रहणं भवति, निष्पन्ने रूपे वा ग्रहणं भवति। तर्हि अयं यः सः एकः एव, तर्हि तस्य आद्युदात्तत्वं कुतः स्यात् इति चेत् आद्युदात्तत्वं तस्य आद्यन्तवदेकस्मिन् इति शास्त्रमादाय भवति। सः एकः एव अस्ति चेदपि तस्मिन् एकस्मिन्नेव आद्युदात्तत्वम् अतिदिश्यते। सम्यक्। अन्तोदात्तत्वं तु दृष्टमेव, कथयति अग्रे। आभ्याम् इत्यादौ अन्तवत्वात् दीर्घादिर्भवति। अभ्याम् इत्यत्र अ इत्यस्य अन्तवद्भावः अत्र अतिदिष्टः भवति, अतः दीर्घादिः भवति, अर्थात् सुपि च इत्यादीनि कार्याणि तत्र सम्भवन्ति इति। आदिना एत्वादिकम् अग्रे वक्ष्यते, बहुवचने झल्येत, एभ्यः इत्यादिषु। समीचीनम्। अग्रे कथयति नाम मूले यः विचारः अस्ति सः सम्पन्नः। अधुना उद्ग्रन्थस्थाः विचाराः केचन व्याख्यात्रा उच्यमानाः वर्तन्ते। ते यथाशक्ति यथा सामर्थ्यम् अस्माभिः श्रोतव्याः, अवगन्तुं च यत्नः विधेयः। किं कथयति? भाष्ये तु आद्यन्तवदित्यपनीय व्यपदेशिवदेकस्मिन् इति सूत्रपाठः शिक्षितः। आद्यन्तवदेकस्मिन् इति न कथनीयं, नाम अस्मिन् सूत्रे आद्यन्तवत् इति एतस्य अपाकरणं कर्तव्यम्। एतत् अपनीय नाम एतत् इतः पृथक्कृत्य अथवा एतत् इतः अपाकृत्य। व्यपदेशिवदेकस्मिन् नाम तस्य आद्यन्तवत् इत्यस्य स्थाने व्यपदेशिवत् इति कर्तव्यं। व्यपदेशिवदेकस्मिन् एवं रीत्या सूत्रपाठः कर्तव्यः इति तत्र भाष्ये उक्तं वर्तते। नाम इति सूत्रपाठः शिक्षितः, नाम एवं रीत्या सूत्रपाठं कुर्वन्तु इति तत्र भाष्यकारेण उक्तं वर्तते, शिक्षा दत्ता वर्तते। किं तस्य प्रयोजनम् इति चेत् कथयति।
तेन इयाय इत्यादौ नाम इयाय इत्यादीनि रूपाणि तत्र सन्ति। कथयति इयाय इत्यादौ एकाचो द्वे प्रथमस्य इति द्विर्भावः। द्विर्भावो नाम द्वित्वम् इति। तर्हि इदानीम् अत्रत्यः विचारः यदि अवगन्तव्यः तर्हि इयाय इत्यस्य रूपसिद्धिः अस्माकं तत्र ज्ञाता भवेत्। अत्र इणगतौ इति धातुः भवति, अदादिगणस्थः अयं धातुः भवति। लिट् लकारस्य प्रसङ्गः अस्ति। लिटः स्थाने तिप् भवति, तिप्तच्छि इत्यादिना सूत्रेण। तस्य स्थाने णल् भवति, परस्मैपदानाम् अणलर्थसु स्थलणल्पमाः। तदनन्तरम् इ अ इति स्थितिः लभ्यते। ततः प्रकृते लिटि धातोरनभ्यासस्य इत्यस्य प्रवृत्तिः भवति, धातोः द्वित्वं भवति। एकाचो द्वे प्रथमस्य इति परिभाषायाः साहाय्येन लिटि धातोरनभ्यासस्य इत्यस्य प्रवृत्तिः भवति। स्थितिः जायते इ अ द्वित्वानन्तरं। तदनन्तरं प्रकृते इ अ इत्यवस्थायां द्वितीयः यः इ इति वर्तते तस्य स्थाने अचुन्यणिति इत्यनेन वृद्धिः भवति। इ ऐ अ। तदनन्तरं अभ्यासः यः वर्तते तस्य अभ्यासस्यासवर्णे इति एकं सूत्रं वर्तते। तेन सूत्रेण इयङादेशः भवति। केन? अभ्यासस्यासवर्णे इत्यनेन। तर्हि का स्थितिः जायते? इय आय अ मेलनेन तत्र इयाय इति रूपं वयं प्राप्नुमः। याय येष इष धातुः चेत् तत्र येष इत्यादीनि रूपाणि अपि सिद्धानि भवन्ति। अत्र कथयति पश्यन्तु। नाम व्यपदेशिपदे कस्मिन् इति सूत्रपाठः शिक्षितः। तेन इयाय इत्यादौ, नाम इयाय इत्यस्य रूपसिद्धिः दृष्टा खलु। इदानीम् एषा पङ्क्तिः यदि अवगन्तव्या तर्हि किञ्चित् तद् तिङन्तपरिचयः अपेक्षितः। तत्रापि विशिष्य लिटः परिचयः अपेक्षितः। भवद्भिः लघुकौमुद्यां वा अथवा प्रथमवृत्तिग्रन्थे वा लिट् सम्बन्धिनि रूपाणि यदि साधितानि स्युः, एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य ततः लिटि धातोरनभ्यासस्य इत्यादीनां सूत्राणां च यदि भवतां किञ्चिद्वा परिचयः अस्ति तर्हि अत्रत्या पङ्क्तिः पूर्णतया अवगन्तुं शक्यते। अन्यथा तिङन्ताधिकारे यदा एकाचो द्वे प्रथमस्य अजादेर्द्वितीयस्य लिटि धातोरनभ्यासस्य इत्यादीनि सूत्राणि पठिष्यन्ते तत्र भवताम् इतोपि स्पष्टता भविष्यति। अस्तु, किं कथयति? इयाय इत्यादौ एकाचो द्वे प्रथमस्य इति द्विर्भावः। नाम तत्र प्रथमः यः एकाच् समुदायः वर्तते तस्य द्वित्वं सम्पद्यते, तस्य द्विर्भावः भवति। नाम अत्र व्यपदेशीवद्भावस्य अपेक्षा का वर्तते? किम्? एकाचो द्वे प्रथमस्य, तस्य अर्थः कः अस्ति? एकाचो द्वे प्रथमस्य इति यत् सूत्रं वर्तते तेन सूत्रेण किम् उच्यते इति चेत् एकाचः नाम तत्र द्वित्वं यत्र कृतं भवति अथवा द्वित्वं यस्य कर्तव्यं भवति सः तस्य धातोः प्रथमः एकाच् समुदायः यः वर्तते तस्य द्वित्वं भवति इति।
यथा भू लिट् इत्यवस्थायां वयं द्वित्वं कुर्मः तर्हि धातोः प्रथमः एकाच् समुदायः कः वर्तते, भू इत्येव वर्तते। एवं खलु। एकः अच् वर्तते यस्मिन् इति तत्र उच्यते। तर्हि प्रकृते इकारः एव अस्ति केवलः। इ अस्माभिः रूपसिद्धिः दृष्टा खलु इयाय इत्यस्य इ णल् इतिप् ईणल् एवं खलु। तत्र इकारः एव अस्ति। तत्र यदि एषः इकारः केवलः तत्र आदिवद्भावं प्राप्नुयात् तर्हि एकाच् त्वं वक्तुं न शक्नुमः। तर्हि तु एकाच् द्वयमत्र लब्धं यदि आदिवद्भावं प्राप्नुयात् वा न वा। अन्तवद्भावमपि न वक्तुं शक्नुमः। कुतः? अन्तवद्भावं कथयामः तर्हि ईसदृशः एव एकः इ तत्र कल्पितः स्यात्। अतः द्वौ ईकारौ तत्र स्यातां, नाम एकाच् त्वं न स्यात्। परन्तु एकाजवयवत्वम् अस्य यदि सम्पादनीयं तर्हि तत्र एकः अच् यः वर्तते इ तत्र समुदायस्य नाम समुदायनिर्माणाय अथवा तस्य एकाच् अवयवत्वस्य निर्माणाय तत्र अवरतः एकं व्यञ्जनं वा भवतु वा न वा। अवरतः एकं वा व्यञ्जनं तत्र भवतु। यथा भू इति यः वर्तते समुदायः सः एकाच् वर्तते अथवा अवयवः इति वक्तव्यम्। एकाच् अवयवः, एकाचोदे प्रथमस्य एकः अच् अस्ति यस्य अवयवस्य धातोः अवयवस्य। अतः भ उ भू बभूव इत्यादिषु यथा साधयामः तद्वत् प्रकृते एकः अच् अस्ति यस्य नाम कस्य। तत्र तु एकः एव इ अस्ति आदौ एव, सः कस्य अवयवः स्यात्। एवं खलु। तर्हि तत्र कश्चन समुदायः कर्तव्यः खलु। यथा भू इत्यादिषु भ उ अनयोः समुदायः भवति वा न वा। प्रथम एकाच् अवयवत्वं तत्र धातोः तदा सम्पद्यते यदा तत्र एकः अच् एकम् अन्यत् किमपि व्यञ्जनमपि भवति। यदि स्वरः एव तत्र स्वरद्वयं द्वौ स्वरौ तत्र स्यातां तर्हि तु एकाच्त्वं तु तस्य नश्यति खलु। आदिवद्भावेन एकाच्त्वं न लभ्यते, अन्तवद्भावेन एकाच्त्वं न लभ्यते। अतः अत्र किं वक्तव्यं, व्यपदेशिवद्भावः वक्तव्यः। व्यपदेशिवद्भावस्य च परिभाषा अस्माभिः पूर्वं पठिता, अत्रापि कथयिष्यति अग्रे। विशिष्टः अपदेशः इत्यादिकं। व्यपदेशिवद्भावेन किं भविष्यति इति चेत् प्रकृते इकारः एकः अस्ति चेदपि तत्र एकाजवयवत्वम् अतिदिष्टं भविष्यति व्यपदेशिवद्भावबलात्। यत्तु आद्यन्तवदेकस्मिन् इति सूत्रबलात् न सिद्ध्यति। आद्यन्तवदेकस्मिन् इति कथयामः तर्हि एकाच्त्वं तत्र न स्यात्। यद्यपि अपरः अच् तत्र नाम न लिख्यते न च दृश्यते, परन्तु तस्य नाम आद्यन्तत्वम् अन्तत्वं वा सम्पादनाय अस्माभिः तथा तत्र युक्तिः आश्रीयते किल। परन्तु एकाचो द्वे प्रथमस्य इत्यस्य क्षेत्रे तथा क्रियते यदि एकाच्त्वम् एव नश्यति, सः दृश्यमानः वा स्यात् अदृश्यमानः वा स्यात्, आदिवत्वं तु प्राप्नोति एव खलु, अन्तवत्वं चापि प्राप्नोति एव। अतः प्राप्ते आदिवत्वे प्राप्ते च अन्तवत्वे तत्र एकाच्त्वस्य अनपायात् एकाचो द्वे प्रथमस्य इत्यस्य नियमस्य अप्रवृत्त्या लिड्धातोरनभ्यासस्य इत्यनेन द्वित्वमपि कर्तुं नैव शक्येत। तस्मात् किं वक्तव्यं, व्यपदेशिवदेकस्मिन् इत्येव कर्तव्यं। नाम व्यपदेशिवद्भावद्वारा तु तत्र आद्यन्तवद्भावः अन्तवद्भावः इत्येव अतिदिश्यते इति नास्ति,
तस्य एकाच्त्वम् अपि नाम एकाजवयवत्वमपि अतिदेष्टुं शक्यते। व्यपदेशिवद्भावे तत्सामर्थ्यम् अस्ति। तस्य च अर्थविषये अस्माभिः किञ्चित् श्रवणं पूर्वमपि कृतं वर्तते। किञ्चिच्च श्रवणम् अधुनापि अस्माभिः अत्र करिष्यते, अग्रे कथयिष्यति व्याख्याता। सम्यक्। अतः भाष्ये इदं स्वारस्यम् अथवा एतदर्थम् उक्तं वर्तते इति भावः इति एकं कारणं। नाम द्विर्भावः अर्थात् द्वित्वं सिद्ध्यति। अपरम् उक्तं धुक् इत्यत्र, धुक् इति प्रयोगः अस्माभिः साधितः खलु दुह धातोः। तत्र दादेर्धातोर्घः इति कृतं, तदनन्तरम् एकाचो बशो भष्जशन्तस्य सधोः इति कृतं। कथं धुक् इत्यत्र च, धुक् इत्यत्र व्यपदेशिवत्वेन धात्ववयवत्वात् भष्भावः सिद्ध्यति। भवन्तः स्मरेयुः एषा पङ्क्तिः तत्र मूले एव अस्माभिः लक्षिता। तत्र एकाचो बशो भष्जशन्तस्य स्थोः इत्यत्र भवन्तः द्रष्टुं शक्नुवन्ति। तत्र आदौ तु झलि इति निवृत्तं स्थोर्ग्रहणसामर्थ्यात्, तदनन्तरं तेनेह न दुग्धं दोग्धा इति उक्तं। तदनन्तरं मूले एव पङ्क्तिः अस्माभिः पठिता, किं व्यपदेशिवद्भावेन धात्ववयवत्वाद् भष्भावः। किञ्च तत्रत्यं प्रसङ्गं पश्यन्ति चेत् अत्रत्यः विषयः पूर्णतया अवगतः भवति। स च प्रसङ्गः अस्माभिः अवगतः वर्तते। तत्र उक्तमासीत्, पक्षः उपस्थापितः आसीत्, ननु दुहेः कुबन्तात् सोर्लोपे दादेर्धातोर्घः इति घत्वे कृते दुघ् इति स्थिते झषन्तम् एकाच्कम्। तस्य धातुत्वात् धात्ववयवत्वाभावात् कथमिह दकारस्य भष्भावेन दकारः स्यात् इति पक्षः उपस्थापितः। तदनन्तरं तत्र मूले उक्तं व्यपदेशिवद्भावेन धात्ववयवत्वात् भष्भावः। तत्रापि इदमुक्तं विशिष्टः उपदेशः व्यपदेशः मुख्यव्यवहारः सः अस्य अस्ति इति व्यपदेशी तेन तुल्यं व्यपदेशीवत् इति। तदेव अत्र पुनः उच्यमानं वर्तते। एकं प्रयोजनं तु व्यपदेशीवद्भावस्य उक्तं, किं याय इत्यादौ एकाचो द्वे प्रथमस्य इति द्विर्भावः। अनन्तरं धुक् इति यः प्रयोगः अस्माभिः साधितः इत्यत्र व्यपदेशिवत्वेन धात्ववयवत्वात् भष्भावश्च सिद्ध्यति। स च भष्भावः अस्माभिः विस्तरेण पूर्वं साधितः, रूपसिद्धिः अपि कृता। धुक् धुग् धुट् धुड् इत्येवं रीत्या चत्वारि रूपाणि आहत्य तत्र अस्माभिः साधितान्यासन् भवन्तः स्मरेयुः। न धुक् धुग् इत्यत्र तु रूपद्वयमेव। आम्, वादृहमुः शृणुः शृणिहाम् इत्यत्र रूपचतुष्टयं साधितमासीत्। धृक् धृग् धृट् धृड् इति अत्र तु रूपद्वयमेव घत्वे सति धुग् धुक् धुक् धुग् इति। अतः आद्यन्तपदे कस्मिन् इति उक्ते सति सर्वाणि प्रयोजनानि न सिद्ध्यन्ति। अतः व्यपदेशिवत् इति तत्र वक्तव्यम् इति कथयति। समीचीनम्। अग्रे कथयति पुनः तदेव, नाम तत्रापि व्याख्यात्रा इदं बोधितमासीत्, अत्रापि स्मारयन्नस्ति। किमर्थं स्मारयन्नस्ति? यत् एतं विषयम् अध्येतारः दार्ढ्येन बुद्धौ स्थापयेयुः। यतोहि व्यपदेशिवद्भावमाश्रित्य शास्त्रे अग्रे अनेकस्मिन् स्थले अनेकं कार्यं साधनीयं भविष्यति। अतः पुनः अस्माकं बुद्धौ आरोपयन्नस्ति, स्थापयन्नस्ति। विशिष्टः अपदेशः मुख्यः व्यवहारः, नाम व्यपदेशो नाम विशिष्टः अपदेशः अर्थात् मुख्यः व्यवहारः, सः अस्य अस्ति इति व्यपदेशी। एवं खलु, मुख्यः इति वत्, व्यपदेशिना तुल्यं व्यपदेशीवत् इति उच्यते खलु। कथयति, एकस्मिन् तदादित्व तदन्तत्व तदवयवत्वादिपर्युक्तकार्यं स्यात् इति फलितम्। व्यपदेशिवद्भावेन एतावन्तः सर्वेपि अर्थाः अत्र लब्धाः भवन्ति। किम्? एकस्मिन् तदादित्व तदन्तत्व तदवयवत्वादिपर्युक्तकार्यं स्यात् इति व्यपदेशिवद्भावेन एतावन्तः सर्वेपि अर्थाः लब्धाः भवन्ति। अतः सूत्रे
आद्यन्तवदिति अपनीय व्यपदेशिवत् इति यदि कुर्याम तर्हि सर्वत्रापि तत्र मर्यादा संरक्षिता भवति, रूपाणि इष्टानि च लब्धानि भवन्ति। सम्यक्। अग्रे कथयति इदं भिस् इति स्थिते। इदानीम् एतावान् विचारः सम्पन्नः। यद्यपि अत्र किञ्चित् भाष्यस्य विचारः अतिरिक्तः उक्तः, परन्तु सर्वोऽपि विचारः अस्माभिः अवगन्तुं शक्यः एव, यतोहि पूर्वं मूले एतत् सम्बन्धिनी काचित् स्पष्टता अस्माभिः प्रागेव सम्प्राप्ता वर्तते। सम्यक्। ततः अग्रे कथयति इदं भिस् इति स्थिते। इदानीम् आभ्यामिति सिद्धं वर्तते, वयं तु इदमिति शब्दस्य पुंसीरूपसिद्धिं कुर्वन्तः स्मः, तदपि न विस्मर्तव्यम्। इदानीं तत्र बहुवचनस्य प्रसङ्गः वर्तते, भिस् प्रत्ययः वर्तते। इदं भिस् इति स्थिते त्यदाद्यत्वे, नाम इदम् इत्यस्य मकारः यः वर्तते तस्य स्थाने अत्वं भवति। इद अभिस् कथयति पररूपे, अर्थात् अतो गुणे इत्यनेन पररूपत्वं भवति। इदभिस् हलिलोपः इत्यनेन इदः लोपः भवति। किम् अवशिष्यते? अभिस् कथयति हलिलोपः इति इदो लोपे अभिस् इति स्थिते अतोभिस् ऐस् इति प्राप्ते, अतोभिस् ऐस् इत्यस्य सम्प्राप्तिर्भवति। अतोभिस् ऐस् इति यदि प्राप्तं तर्हि तु एभिः इति रूपं भविष्यति वा? न खलु। ऐः इति रूपं भविष्यति, यथा राम ऐस्, रामैः इतिवत् ऐस्, ऐः इति रूपं भविष्यति, परन्तु भिसादेशः अत्र नापेक्षितः। तर्हि किं कर्तव्यं? तर्हि तादृशं किमपि वचनम् आरब्धव्यं येन प्रकृते भिसादेशः, भिस् इत्यस्य स्थाने ऐसादेशः यथा न स्यात्। सूत्रं तदर्थमग्रे आरभ्यते। सूत्रं च वर्तते एवं, तत्र नेदमदसोरकोः इत्यस्ति। सूत्रस्य पदपरिचयः सम्प्राप्तव्यः। न इति अव्ययपदं भवति। इदमदसोः इति द्वितीयं पदं भवति। इदं षष्ठीविभक्तेः द्विवचनान्तं रूपं भवति। अकोः इति तृतीयं पदं भवति। इदं प्रकृतेपि षष्ठीविभक्तिः एव भवति, द्विवचनं च भवति। ततः इदञ्च अदश्च, नाम विग्रहः द्रष्टव्यः। अत्र आदौ इदमदसोः इत्यस्य विग्रहः द्रष्टव्यः। इदञ्च अदश्च, इदमदसौ तयोः, इदमदसोः इति। अकोः नास्ति क ययोः, अथवा नास्ति ककारः, क अर्थात् ककारः, नास्ति क ययोः तौ अकौ, तयोः अकोः। सम्यक्। एवं बहुव्रीहिः अत्र द्रष्टव्यः। प्रकृते अतोभिस् ऐस् इत्यस्मात् सूत्रात् भिसः ऐस् इति अनुवर्तते। तदेव व्याख्याता कथयति अतोभिस् ऐस् इत्यतः भिस् इत्यनुवर्तते। अकोरिति षष्ठी, न विद्यते ककारः ययोः इति बहुव्रीहिः, तदाह अककारयोः इत्यादिना मूले पश्यामः। अककारयोः इदमदसोः, नाम ककाररहितौ एतौ यदा भवतः, अर्थात् अव्ययसर्वनाम्नामकचप्राक्टेः इत्यादिना प्रकृते कथञ्चिदपि कप्रत्ययः न लब्धः स्यात्। एवं खलु। अककारयोः इदमदसोः, नाम इदमिति शब्दः, अदस् इति शब्दश्च यः ककाररहितः वर्तते तस्य भिसः ऐस् न स्यात्, नाम भिस् इत्यस्य स्थाने ऐस् इति आदेशो न भवति। समीचीनं। ततः अधुना
सत्सु निमित्तेष्वपि प्रकृतिभिः सह स्थाने ऐस आदेशस्य प्रवृत्तिः भवितुं नार्हति। अतः तदेव अग्रे कथयति एत्वं मूले उक्तं खलु एत्वं केन बहुवचने झल्लि बहुवचने झलि इत्यनेन इति शेषः अर्थात् बहुवचने झल्येत् इत्यस्य सूत्रं तेन एत्वं भवति। अतः एभिस् मेलनेन एभिस् सस्यऋत्विसर्गे सति एभिः इति प्रयोगः तत्र सिद्धो भवति। समीचीनं। ततः तृतीया विभक्तेः रूपाणि सिद्धानि। चतुर्थी विभक्तेः एकवचनस्य प्रसङ्गः वर्तते। तत्र कथयति व्याख्याता ङै विशेषमाः। ङै अर्थात् ङे इत्यस्य एकारान्तस्य सप्तमी विभक्तेः एकवचनान्तं रूपं भवति ङै। तत्र कः विशेषः अस्ति इति तं विशेषं कथयति। स्थितिः का वर्तते इदम् ए कथयति अत्वम् इत्यादि नाम इदम् ए इत्यदादिनामः इत्यनेन मकारस्य अ इद अ ए पररूपम् इद ए सम्यक्। तदेव कथयन्नस्ति व्याख्याता ङेः स्मै इत्यन्वयः ङेः स्थाने स्मै अपि भविष्यति इति भावः। तर्हि कथयति इदम् ए इति स्थिते तदाद्यत्वे पररूपे इद ए इति स्थिते ङेर्यादेशं बाधित्वा नाम ङेः य इति आदेशः न भवति। कुतः सर्वनामशब्दः एषः इदमिति इति कृत्वा सर्वनाम्नः स्मै इति स्मै भावः इत्यर्थः। नाम अस्य ङे इत्यस्य स्थाने स्मै इति आदेशो भवति। एवं खलु इद स्मै इति खलु स्थितिः लभ्यते। इद स्मै इत्यवस्थायाम् अत्रैव कश्चन विचारः अग्रे उच्यमानः वर्तते। अत्र कश्चन सैद्धान्तिकः विचारः क्रियमाणः वर्तते। रूपं किं साधनीयमस्ति अस्मै, परन्तु अत्र केचन विचाराः वर्तन्ते सरलाः एव पठितपूर्वाः एव, परन्तु ते स्मर्तव्याः अत्र तावदेव। कथयति ननु इद ए अर्थात् स्मै आदेशादपि प्राक्तनी स्थितिः या वर्तते ङे इत्यस्य ए इति अवशिष्यते यस्याम् अवस्थायां तत्रत्यमेव विचारं कुर्वन्नस्ति। कथयति ननु इद ए इति स्थिते स्मै भावात् परत्वात् अनादेशे नाम स्मै इति एतस्य प्राप्तेः पूर्वमेव तत्र सर्वनाम्नः स्मै इति सूत्रापेक्षया परत्वं भजते किम् अनाप्यकः अककारस्य इदमः इदः अन् स्यात् आपि विभक्तौ। एवं खलु तर्हि इद इत्यस्य स्थाने अन् इति आदेशः कर्तव्यः। एवं खलु अनेन इत्यत्र अस्माभिः साधितः खलु सः आदेशः। तर्हि तत्रुच्यते नाम इद ये स्थिते ङेरे आदेशं बाधित्वा नाम ङेः य इति आदेशः यः वर्तते तस्य बाधं कृत्वा एव अनाप्यकः इत्यनेन इद इत्यस्य स्थाने अन इति आदेशः स्यात्। कथयति ङेरे आदेशं बाधित्वा नैव मया सम्यगेव पठ्यते किल सम्यक् ननु इद ए इति स्थिते स्मै भावात् परत्वात् अनादेशे अग्रे कथयति विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति न्यायेन पुनः स्मै भावो न स्यात्। एवं खलु ङेर्यादेशः यः वर्तते तस्य बाधः परत्वात् अनाप्यकः इत्यनेन सूत्रेण स्यात्। एवं खलु तर्हि ङेः यादेशस्य बाधः अनाप्यकः इत्यनेन सूत्रेण यदि जातः तर्हि स्मै इति आदेशः एव न स्यात्।
स्मै इति आदेशः ङेर्यादेशस्य अपवादः एवं खलु। परन्तु ङेर्यादेशमपि क्षन्तव्यः, सर्वनाम्नः स्मै इति आदेशम् अपि प्रबाध्य परत्वात् अनादेशः प्रवर्तेत इति खलु उच्यमानं वर्तते। तर्हि अनादेशः यदि कृतः एवं खलु, इद ए इति स्थितिः खलु, इद इत्यस्य स्थाने अनादेशः इन् अन् अ ए अन ए अन् इत्यस्य नकारस्य इति संज्ञा खलु भवति। तत्र विद्यमानः नकारस्तु न गृह्यते। नैव नैव तस्य नकारस्य इति संज्ञा न भवति, यतोहि अनेन इत्यत्र प्रथमः यः नकारः वर्तते सः तु तत्र अपेक्षितः वर्तते। सम्यक्। अतः अनेकालेव सः आदेशः। प्रकृते यदि अनादेशः जातः तर्हि तु अनिष्टं रूपं निश्चयेन लप्स्यते। अस्मै इति न लप्स्यते, अनस्मै इति किमपि लप्स्यते। सम्यक्। अतः तदेव कथयति, नाम विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति न्यायेन पुनः स्मै भावः न स्यात्, नाम पुनः स्मै इति आदेशः न स्यात्। स्यात् यदि अपि तर्हि अपि अनिष्टं रूपमेव अस्ति खलु। रूपं किं साधनीयमस्ति अस्माभिः? अस्मै। अस्मै इति रूपं लप्स्यते वा? न खलु। अन् अ स्मै इद इद ए इत्यवस्थायां खलु अस्माभिः अनादेशः कृतः। स्मै इत्यस्य बाधः कृतः चेत् तर्हि अन् अ ए अन ए वृद्धिः अनै इति अनिष्टं रूपं किमपि स्यात् वा न वा? अपि च परत्वात् यदि अनाप्यकः इति पूर्वं प्रवृत्तं सूत्रं, तर्हि तुल्यबलविरोधे सति, नाम तुल्यबलविरोधः अत्र भवति, नाम आदौ ङेर्यः इति प्रवर्तेत अथवा अनाप्यकः इति प्रवर्तेत। तर्हि तत्र उच्यते परत्वात् अनाप्यकः इति प्रवर्तताम्। तर्हि परत्वात् अनाप्यकः इति यदि प्रवृत्तः तर्हि स्मै इति आदेशः एव न स्यात्, ए इति तथैव तिष्ठेत्। कुतः? विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति न्यायः अस्माभिः पूर्वमपि असकृतश्रुतः वर्तते। मूले तु एतावता न पठितः इति अहं स्मरामि। तर्हि विप्रतिषेधे अस्मिन् नाम तुल्यबलविरोधे सति यस्य बाधः जातः तस्य बाधः जातः सः पुनः न उत्तिष्ठति, सः मृत एव। कथयति इति न्यायेन पुनः स्मै भावो न स्यात् इत्यतः आहा नित्यत्वादिति मूले पश्यन्तु। अत्वम् इत्युक्तं खलु, तदनन्तरम् उक्तं तत्र नित्यत्वात् ङेः स्मै, नाम नित्यत्वात् ङे इत्यस्य स्थाने स्मै इति आदेशः। एवं खलु भवन्तः नित्यशास्त्रस्य लक्षणं स्मरेयुः अथवा नित्यत्वस्य लक्षणं स्मरेयुः। कृताकृतप्रसङ्गी यः विधिः सः नित्यः। नाम प्रकृते अनादेशं कुर्मः चेदपि सः स्मै भवितुम् अर्हत्येव। कुतः? तस्य निमित्तानि सन्ति। अनादेशं न कुर्मः चेदपि ङेः स्थाने स्मै इति आदेशः भवितुमेव अर्हति। तदेव व्याख्याता कथयन् अस्ति। कृते अकृतेपि अनादेशः क्रियते न क्रियते चेदपि प्रवृत्तियोग्यतया, नाम प्रवृत्त्यर्थं योग्यता वर्तते कस्य? स्मै इति आदेशस्य। कथयति स्मै भावस्य नित्यत्वात् अनादेशात् प्रागेव, नाम नित्यत्वात् अनादेशात् पूर्वं तत्र स्मै भावः प्रवर्तते। स्मै भावे कृते, नाम स्मै भावः आदौ तत्र भवति। अनादेशस्य हलिलोपेन बाधः इति भावः, नाम स्मै इति प्रवर्तते तदा हलिलोपः, अककारस्य इदमः इदः, अककारस्य इदमः इदः लोपः स्यात् आपि हलादौ। तर्हि इदानीं एतावता ङे यावता अस्ति तावता तु अजादिरेव विभक्तिः एषा। का? चतुर्थी विभक्तेः एकवचने ङे इति। यदा स्मै इति आदेशः जातः तदा तु हलादित्वम् अस्याः विभक्तेः खलु सम्पद्यते। हलादित्वं यदा सम्पन्नं तर्हि तु हलिलोपः इति अनाप्यकः इति सूत्रं प्रबाध्य प्रवर्त्स्यति। अवगम्यते किल? अतः हलिलोपः इति प्रवृत्तः यदि, तर्हि इदा स्मै इत्यवस्थायाम् इद् इति भागस्य हलिलोपः इत्यनेन लोपः। अस्मै अस्मै
इति रूपं तत्र अस्माकं सविधे उपलब्धं भवति, यच्च इष्टम् अपि वर्तते। समीचीनं। ततः तर्हि अस्मै इति रूपम् एवं सिद्ध्यति, अस्माभिः बुद्धौ स्थापनीयम्। अग्रे कथयति आभ्याम् इति तत्र व्याख्याता कथयति आभ्याम् इति, अर्थात् मूले आभ्याम् इति प्रयोगः दृश्यते खलु। पूर्ववत् नाम यथा पूर्वं प्रयोगः वर्तते तद्वत् अत्रापि वर्तते इति भावः। ततः न पूर्ववत् नाम कथं प्रक्रिया स्मर्तव्या। इदं भ्याम्, यथा द्विवचने अधुनैव वयं साधयित्वा निवृत्ताः। ततः हलिलोपः इत्यनेन इद् इत्यस्य लोपः अभ्यां सुपि च, नाम आद्यन्तपदे एकस्मिन् इत्यादिकं कृत्वा सुपि च आभ्याम् इति रूपं भवति, तद्वत् अत्रापि सिद्ध्यति इति भावः। सम्यक्। बहुवचने अर्थात् चतुर्थी विभक्तेः बहुवचने अस्ति रूपं किम्, एभ्यः इति मूले दत्तवान्। एभ्यः कथयति तदाद्यत्वं, क्षन्तव्यः त्यदाद्यत्वं, नाम इद अभ्यस् पररूपम् इदभ्यस्। ततः तत्र इद इत्यत्र यः अकारः वर्तते तस्य बहुवचने झल्येत् इत्यनेन एत्वं भवति खलु, परन्तु ततः पूर्वं कथयति हलिलोपः इत्यनेन इद् इत्यस्य लोपः भवति। बहुवचने झल्येत् इति एत्वञ्च इति भावः। बहुवचने झल्येत् इत्यनेन एत्वं भवति, अस्थाने ए भवति, अत्रापि आद्यन्तपदे एकस्मिन् इति आनेयमेव। अतः एत्वे सति एभ्यस् एभ्यः, यथा रामेभ्यस् रामेभ्यः तद्वत् एभ्यस् एभ्यः अथवा सर्वेभ्यः सर्वेभ्यः इतिवत् अत्रापि रूपम् एभ्यः इति एतावत् श्रूयते अथवा सिद्ध्यति। समीचीनं। ततः पञ्चमी विभक्तेः एकवचनम् अस्ति, अस्मात् इति रूपं भवति। कथं सिद्धिः कथयति तदाद्यत्वम्, अर्थात् इदं ङसि इति भवति खलु। तर्हि का स्थितिः जाता, इद अस्, ङसि इत्यस्य अस् अवशिष्यते, पररूपत्वम्। इद अस् नैव, पररूपत्वानन्तरम् इद अस् हलिलोपः, इद इत्यस्य लोपः अस् कथयति ङसिञोः इति स्मात् इति भावः। नाम ङसिञोस्मात्स्मिनौ इत्यनेन सूत्रेण स्मादादेशः भवति। अतः तत्र अस्मात् अस्मात् इति रूपं सिद्धं भवति। द्विवचने आभ्यां पूर्ववत्, इदं भ्यां हलिलोपः, अभ्यां सुपि च आभ्यां। बहुवचने एभ्यः हलिलोपः, अभ्यस् बहुवचने झल्येत् एभ्यस् एभ्यः इति रूपं च तत्र सिद्धं भवति। षष्ठीविभक्तेः एकवचनस्य रूपं लिखति किम्, अस्य मूले तत्र व्याख्याता तत् साधयति तदाद्यत्वम्, अर्थात् इदं ङस् इदम् अस्। सम्यक्। त्यदाद्यत्वम्, इद अस् पररूपत्वम्, इद अस् स्यादेशः। स्यादेशः केन, टाङ् सिंसामिनात् स्याः इत्यनेन। अतः अस्य अस्य इति प्रयोगः सिद्धः भवति षष्ठीविभक्तेः एकवचने। कथयति हलिलोपश्चेति भावः, तदेव इद इत्यस्य नाम इदस्य इद् इत्यस्य लोपः भवति। अर्थात्
इद इत्यत्र इद् इत्यस्य लोपः भवति, अस्य अस्य इति रूपं भवति। द्विवचनस्य प्रसङ्गः वर्तते। अनयोः इति रूपं भवति, इदम् ओस् इति स्थितिः भवति। कथयति अग्रे तदाद्यत्वं, क्षन्तव्यः त्यदाद्यत्वं, नाम मकारस्य स्थाने अकारः, इद अस् एवं खलु। क्षन्तव्यः ओस् पररूपत्वम्, इद ओस् अनाप्यकः अनेन सूत्रेण। इदानीं हलादिः विभक्तिः परतः नास्ति, अतः हलिलोपः न भविष्यति। अतः अनाप्यकः इत्यनेन इद् इत्यस्य स्थाने अनादेशः। का स्थितिः जाता? अन् अ ओस्, अन ओस् इति लब्धं। तदनन्तरम् ओसि च इत्यनेन एत्वम्। अन इत्यत्र नकारोत्तरवर्तीयः अकारः वर्तते, तस्य स्थाने एकारः भवति। अने ओस् अयादेशः, अनय ओस् सस्यऋत्वे विसर्गे सति अनयोः इति रूपं सिद्धं भवति। तदेव कथयति ओसि च इति एत्वम् अयादेशश्चेति भावः, अयादेशोऽपि भवति इति। सम्यक्। ततः कथयति षष्ठी बहुवचनस्य रूपम् अग्रे कथयति येषामिति। तत्र कथयति आमि त्यदाद्यत्वम्, अर्थात् इदम् आम् इत्यवस्थायाम् इदम् इत्यत्र यः मकारः तस्य अत्वं त्यदादिनामः, त्यदादिनामः। अतः इद अ आम् पररूपत्वम्, इद आम् सुट् आमि सर्वनाम्नः सुट्। इद साम् हलिलोपः, इद् इत्यस्य लोपः भविष्यति, अतः सुटि सति हलादित्वं लब्धम्। अतः इद् क्षन्तव्यः अ आम्, क्षन्तव्यः अ साम् एत्वषत्वे, अर्थात् बहुवचने झल्यति इत्यनेन एत्वं भवति। ए साम् आदेशप्रत्यययोः इत्यनेन षत्वं भवति। एषाम् येषाम् इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः तत्र अग्रे कथयति अस्मिन् इति। सप्तमीविभक्तेः एकवचनस्य खलु क्रमः। कथयति अत्वम्, अर्थात् त्यदाद्यत्वम्। इदं ङि, इदम् इत्यस्य मकारस्य अत्वम्, इद अ ङि पररूपत्वम्, इद ङि। तदनन्तरं स्मिन्, अर्थात् ङसिङयोः स्मात् स्मिनौ इत्यनेन ङि स्थाने स्मिनादेशः। अस्मिन्, अस्मिन् आम्, परन्तु अत्र हलिलोपः इत्यनेन इद् इत्यस्यापि लोपः कर्तव्यः खलु। सत्यं, तद् अधुना कर्तव्यः, मया पूर्वमेव उक्तः खलु। तेन इद् इत्यस्य लोपः, यतः स्मिनि सति, सत्यं स्मिनादेशात् पूर्वम् इद् इत्यस्य लोपः कर्तुं न शक्यते, यतोहि ङि इति तु अजादिविभक्तिः वर्तते। स्मिनादेशानन्तरमेव तत्र हलादित्वं सम्पद्यते। हलादित्वे सत्येव च हलिलोपः इत्यस्य प्रवृत्तिः अपि भवति। सम्यक् उक्तं हलिलोपश्चेति भावः। ततः तत्र इदं सिद्धं द्विवचने आवयोः। अस्मिन् इति रूपं मूले अपि दत्तं वर्तते। आवयोः इति न अनयोः, क्षन्तव्यः। द्विवचने अनयोः, यथा षष्ठीद्विवचने साधितं तद्वदत्रापि। इदम् ओस् अनाप्यकः, अन् अ ओस्, अन ओस्, अने ओस्, अनय ओस्, अनयोस्, अनयोः पूर्ववत्। बहुवचनस्य रूपं दत्तम्। एष्विति व्याख्यात्रा मूलेऽपि प्रदत्तं वर्तते। एषु। इदं सुप्, सुपः सु अवशिष्यते। कथयति अत्वम्, अर्थात् मकारस्य अकारादेशः। इद अ सु पररूपत्वम्, इद सु हलिलोपः,
इत्यनेन इद् इत्यस्य लोपः। अ सु एत्वषत्वे अर्थात् बहुवचने झल्येत् इत्यनेन अकारस्य एत्वम्। ए सु ततः सकारस्य षत्वम्। ए षु एषु इति रूपं तत्र भवति सिद्धम्। समीचीनम्। एवं रीत्या भवन्तः अपि एकैकस्यापि अत्र रूपस्य सर्वासु विभक्तिषु रूपसिद्धिं मनसि चिन्तयन्तु। मया सह तु शृण्वद्भिः भवद्भिः चिन्तिता एव स्यात्, परन्तु एकवारम् आत्मावलम्बनत्वेन पार्थक्येनापि चिन्तयन्तु, तदा दार्ढ्यं भविष्यति बुद्धौ। अग्रे अग्रे च विषयाणां स्पष्टता भविष्यति। तानि तानि सूत्राणि च अपेक्षितसमये स्वयमेव स्फुरितानि भविष्यन्ति। सम्यक्। अग्रे कथयति ककारयोगे द्विती मूले पश्यन्तु। ककारयोगे तु अयकम् इमकौ इमके इमकम् इमकौ इमकान् इमकेन इमकाभ्याम् इत्यादि। अस्तु, इमानि सर्वाणि अपि रूपाणि अस्माभिः साधनीयानि वर्तन्ते, परन्तु ततः पूर्वं तत्र अककारयोः इत्यस्य द्वयोः सूत्रयोः अस्माभिः, द्वयोः न त्रिषु सूत्रेषु अस्माभिः तत्र प्रवृत्तिः दृष्टा अस्ति। एवं खलु? तत्र इदम् इति शब्दविषये मुख्यतया यद्यपि इदमोमः इत्यतः सूत्राणि आरब्धानि, इदमोमः इदोयि पुंसि दश्च इति, परन्तु प्रकृते अनाप्यकः हलिलोपः नेदमदसोरकोः इत्यादिषु सूत्रेषु सर्वत्र अककारभूतस्य एव इदं शब्दस्य अथवा अदस् शब्दस्य, नेदमदसोरकोः इत्यत्र तु इदं शब्दस्य अदस् शब्दस्य च कीदृशस्य ककाररहितस्य। तच्च सप्तमाध्यायस्य प्रथमपादस्य 11 सूत्रं भवति। पुनः अनेन इत्यादिषु अनाप्यकः इत्यत्र पठितं, तत्रापि अकः इति अस्ति, अर्थात् अककारस्य इदः अन् स्यात्। अयमेव अकः इति विषयः हलिलोपः, अर्थात् साक्षात् अग्रिमे सूत्रेपि अनुवृत्तिं भजते। अतः तत्रापि अक इत्यस्य सम्बन्धः अनुवर्तनं वा भवति। अतः सर्वत्रापि अककारस्य इदं शब्दस्य इति कुतः उक्तं, तत्र अस्ति प्रयोजनं। तदेव उक्तम् अत्र। ककारयोगे तु अयकम्, अर्थात् तत्र ककारयोगे सति ककारे युक्ते यानि यानि कार्याणि तत्र एतावता उक्तानि अस्माभिः, यत्र यत्र अककारस्य इति निषेधः पठितः तत्र तत्र तत्तत् कार्यं न भविष्यति। कुतः? निषेधवशात्। परन्तु पश्यन्तु, प्रथमाविभक्तेः एकवचनस्य रूपम् अस्माभिः साधितमत्र अयम्। तत्र किम् एषः विषयः आसीत् वा? तत्र तु अस्माभिः इदमोमः इति पठितं। तस्य कः अर्थः? इदमः मस्यमः स्यात्, तदाद्यत्वापवादः। तदनन्तरम् इदोय पुंसि, अर्थात् इदः अय स्यात् पुंसि इति पठितं। तत्र तु उभयत्रापि अककारस्य इदमः इति निषेधस्तु न दृश्यते। तथापि कोऽभिप्रायः अत्र? नाम किम् अत्र यद् अग्रे त्रिसूत्री अस्माभिः या पठिता, का? अनाप्यकः हलिलोपः नेदमदसोरकोः, तत्त्रिसूत्र्यपेक्षया पूर्वं प्रथमायां द्वितीयायां च यानि सूत्राणि प्रवृत्तानि तत्रापि ककारसहितं रूपं किञ्चित् भिन्नं भवति वा इति। तर्हि तत्र कथयति, तदेव अस्माभिः अत्र अधुना द्रष्टव्यं वर्तते। तदेव अग्रे कथयति अयकम्। अयकम् इत्यतः रूपसिद्धिं वयम् अग्रे द्रक्ष्यामः। व्याख्यातारमपि अग्रिमे पाठे वयम् इतः अग्रे श्रोष्यामः, पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 13 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।